श्रीजगदम्बायै नमः। एकत्रिंशोऽध्यायः। व्यास उवाच इति तेषां वचः श्रुत्वा शुम्भः दैत्यपतिः तथा उवाच सैनिकानाशु कोप आकुलितलोचनः। शुम्भ उवाच जाल्माः किं ब्रूत दुर्वाच्यं कृत्वा जीवितुम् उत्सहे निगत्य सचिवान् भ्रातॄन् निर्लज्जः विचरामि किं कालः कर्ता शुभानां वा अशुभानां बलवत्तरः। का चिन्ता मम दुर्वारे तस्मिन् ईशे अपि अरूपके यद्भवति तद्भवतु यत्करोति करोतु तत् न मे चिन्ता अस्ति कुत्रापि मरणात् जीवनात् तथा स कालो अपि अन्यथा कर्तुं भावितः न ईशते क्वचित् न वर्षति च पर्जन्यः श्रावणे मासी सर्वथा कदाचित् मार्गशीर्षे वा पौषे माघे अथ फाल्गुने अकाले वर्षति वा आशु तस्मात् मुख्यः न च अस्ति अयं कालः निमित्तमात्रं तु दैवं हि बलवत्तरं दैवेन निर्मितं सर्वं न अन्यथा भवति इति अधः दैवमेव परं मन्ये दिक् पौरुषम् अनर्थकं जेतायः सर्वदेवतानां निशुम्भः अपि अनया हतः रक्तबीजः महाशूरः सोऽपि नाशं गतो यथा तदा अहं कीर्तिम् उत्सृज्य जीवित आशां करोमि किं प्राप्ते काले स्वयं ब्रह्मा परार्धद्वयसम्मिते निधनं याति तरसा जगत्कर्ता स्वयं प्रभुः चतुर्युगसहस्रं तु ब्रह्मणः दिवसे किल पतन्ति भवनात् पञ्च नव च इन्द्राः तथा पुनः तथा एव द्विगुणे विष्णुः मरणाय उपकल्पते तथैव द्विगुणे काले शङ्करः शान्तिमेति च का चिन्ता मरणे मूढाः निश्चले दैवनिर्मिते महीधराणां च नाशः सूर्य शशाङ्कयोः जातस्य हि ध्रुवं मृत्युः ध्रुवं जन्म मृतस्य च अध्रुवे अस्मिन् शरीरे तु रक्षणीयं यशः स्थिरं रथो मे कल्प्यतां शीघ्रं गमिष्यामि अजिरे जयो वा मरणं वापि भवतु अद्य एव दैवतः इत्युक्त्वा सैनिकान् शुम्भः रथम् आस्थाय सत्वरः प्राययौ अम्बिका यत्र संस्थिता तु हिमाचले सैन्यं प्रचलितं तस्य संगे तत्र चतुर्विधं हस्ति अश्व रथ पादाति संयुतं स आयुधं बहु तत्र गत्वा अचले शुम्भः संस्थितां जगदम्बिकां त्रैलोक्यमोहिनीं कान्ताम् अपश्यत् सिंहवाहिनीं सर्वाभरणभूषाढ्यां सर्वलक्षणसंवृतां स्तूयमानां सुरैः कस्तैः गन्धर्वयक्षकिन्नरैः पुष्पैश्च पूजमानाञ्च मन्दारपादप उद्भवैः कुर्वाणं शङ्खनिनदं घण्टानादं मनोहरं दृष्ट्वा तां मोहम् अगमत् शुम्भः कामविमोहितः पञ्चबाण आहतः कामन् मनसा सम् अचिन्तयत् अहो रूपम् इदं सम्यक् अहो चातुर्यम् अद्भुतं सौकुमार्यं च धैर्यं च परस्पर विरोधि यत् सुकुमार अति तन्वङ्गी सद्यः प्रकट यौवना चित्रमेतत् असौ बाला कामभाव विवर्जिता कामकान्ता समारूपे सर्वलक्षणलक्षिता अम्बिका इयं किम् एतत्तु हन्ति सर्वान् महाबलान् उपायः को अत्र कर्तव्यः येन वे वशगा भवेत् न मन्त्रा वा मरालाक्षी साधने सन्निधौ मम सर्वमन्त्रमयी एषा मोहिनी मदगर्विता सुन्दरी इयं कथं मे स्यात् वशगा वरवर्णिनी पातालगमनं मे अद्य न युक्तं समराङ्गणात् सामधान विभेदैश्च न इयं साध्या महाबला किं कर्तव्यं क्व गन्तव्यं विषमे समुपस्थिते मरणं न उत्तमं च अत्र स्त्रीकृतं तु यशः अपहृत् मरणं ऋषिभिः प्रोक्तं संगरे मंगल आस्पदं यत्तत् समानबलयोः योधयोः युद्धतोः किल प्राप्ता इयं दैवरचिता नारी नरशतोत्तमा नाशाय अस्मत्कुलस्य इह सर्वथा अबला वृथा किं सामवाक्यानि मया योज्यानि साम्प्रतं हननाय आगता हि एषा किं नु साम्ना प्रसीदति न दानैश्च चालितुं योग्या
नानाशस्त्रविभूषिता भेदस्तु विफलः कामं सर्वदेव वशानुगा तस्मात् मरणं श्रेयः न संग्रामे पलायनं जयो वा मरणं वा अद्य भवतु एव यथाविधि। व्यास उवाच इति संचिन्त्य मनसा शुम्भः सत्त्व आश्रितः अभवत् युद्धाय सुस्थिरः भूत्वा ताम् उवाच पुरस्थितां देवी युध्यस्व कान्ते अद्य वृथा अयं ते परिश्रमः मूर्खा असि किल नारीणां न अयं धर्मः कदाचन नारीणां लोचने बाणाः भ्रुवौ एव शरासनं हावभावाः तु शस्त्राणि पुमान् लक्ष्यं विचक्षणः सन्नाहश्च अंगरागो अत्र रतश्चापि मनोरथः प्रजल्पितं बेरी शब्दः न अन्यः कदाचन अन्य अस्त्रधारणं स्त्रीणां विडम्बनम् असंशयं लज्जा एव भूषणं कान्ते न च दार्ढ्यं कदाचन युध्यमाना वरा नारी कर्कशा इव अभिदृश्यते स्तनौ संगोपनीयौ वा धनुषः कर्षणे कथं क्व मन्दगमनं कुत्र गदाम् आदाय धावनं बुद्धिदा कालिका ते अत्र चामुण्डा परनायिका चण्डिका मन्त्रम् अध्यस्ता लालने असुस्वरा शिवा वाहनं मृगराडास्ते सर्वसत्त्वभयङ्करः वीणानादं परित्यज्य घण्टानादं करोषि यत् रूपयौवनयोः सर्वं विरोधि वरवर्णिनि यदि ते सङ्गरे इच्छा अस्ति कुरूपा भव भामिनी लम्बोष्ठी कुनखी क्रूरा द्वांक्षवर्णा विलोचना लम्बपादा कुदन्ती च मार्जारनयन आकृतिः ईदृशं रूपमास्थाय तिष्ठ युद्धे स्थिरा भव कर्कशं वचनं ब्रूहि ततो युद्धं करोमि अहम् ईदृशं सुदतीं दृष्ट्वा न मे पाणिः प्रसीदति हन्तुं त्वां मृगशावाक्षि कान्तोपमे मृदे। व्यास उवाच इति ब्रुवाणं कामार्थं वीक्ष्य तं जगदम्बिका स्मितपूर्वम् इदं वाक्यम् उवाच भरतोत्तम। देवी उवाच किं विषीदसि मन्दात्मन् कामबाणविमोहितः प्रेक्षिका अहं स्थिता मूढा कुरु कालिकया मृदं चामुण्डया वा कुर्वते तव योग्ये रणाङ्गणे प्रहरस्व यथा कामं न अहं त्वां योद्धुम् उत्सहे इत्युक्त्वा कालिकां प्राह देवी मधुरया गिरा जहीयेनं कालिके क्रूरे क्रूरप्रियम् आहवे। व्यास उवाच इत्युक्ता कालिका कालप्रेरिता कालरूपिणी गदां प्रगृह्य तरसा तस्थौ आजौ कृत उद्यमा तयोः परस्परं युद्धं बभूव अतिभयानकं पश्यतां सर्वदेवानां मुनीनां च महात्मनां गदाम् उद्यम्य शुम्भो अथ जगान कालिकां रणे कालिका दैत्यराजानं गदया न्यहनत् भृशं बभञ्ज अस्य रथं चण्डी गदया कनकोज्ज्वलं करान् हत्वा जगान आशु दारुणस्वना स पदातिः गदां गुर्वीं समादाय क्रुधान्वितः कालिका भुजयोः मध्ये प्रहसन् अहनत् तदा वञ्चयित्वा गदाघातं खड्गमादाय सत्वरा चिच्छेद अस्य भुजं सव्यं स आयुधं चन्दनार्चितं स छिन्नबाहुः वीरतः गदापाणिः परिप्लुतः अचिरेण समागम्य कालिकाम् अहनत् तदा काली च करवालेन भुजं तस्य अथ दक्षिणं चिच्छेद प्रहसन्ति सा स गदं किल साङ्गदं स अंगदं कर्तुं प्रहारं स कुपितः प्राययौ जवात् काली चिच्छेद चरणो खड्गेन अस्य त्वरान्विता सञ्छिन्नकरपादः अपि तिष्ठ तिष्ठ इति च अब्रुवन् धावमानः ययो आशु कालिकां भीषयन्निव तम् आगच्छन्तम् आलोक्य कालिका कमलोपमं चकर्तमस्तकं कण्ठात् रुधिर ओगवहं वृषम् छिन्ने असौ मस्तके भूमौ पपात गिरिसन्निभः प्राणाः विनिर्ययुः तस्य देहात् उत्क्रम्य सत्वरं गत असुं पतितं दैत्यं दृष्ट्वा देवाः स वासवाः तुष्टुवुः तां तदा देवीं चामुण्डां कालिकां तथा बभुः वाताः शिवाः तत्र दिशश्च विमला वृषं बभूवश्च अग्नयः होमे प्रदक्षिणशिखाः शुभाः हतशेषाश्च ये दैत्याः प्रणम्य जगदम्बिकां त्यक्त्वा आयुधानि ते सर्वे पातालं प्रायेयुः नृप एतत्ते सर्वमाख्यातं देव्याः चरितमुत्तमं शुम्भादीनां वधं चैव सुराणां रक्षणं तथा एतदाख्यानकं सर्वं पठन्ति भुवि मानवाः शृण्वन्ति च यदा सदा भक्त्या ते कृतार्थाः भवन्ति हि अपुत्रः लभते पुत्रान् निर्धनश्च धनं बहु रोगी च मुच्यते रोगात् सर्वान् कामान् अवाप्नुयात् शत्रुतः न भयं तस्य य इदं चरितं शुभं शृणोति पठते नित्यं मुक्तिमान् जायते नरः इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे शुम्भवधो नाम 31 सर्वं जगदम्बार्पणमस्तु।
अथ द्वात्रिंशोऽध्यायः। जनमे उवाच महिमावर्णितः सम्यक् चण्डिकायाः त्वया मुने केन च आराधिता पूर्वं चरित्रत्रययोगतः प्रसन्ना कस्य वरदा केन प्राप्तं फलं महत् आराध्य कामदां देवीं कथयस्व कृपानिधे उपासनाविधिं ब्रह्मन् तथा पूजाविधिं वद विस्तरेण महाभाग होमस्य च विधिं पुनः। सूत उवाच इति भूपवचः श्रुत्वा प्रीतः सत्यवतीसुतः प्रत्युवाच नृपं कृष्णः महामाया प्रपूजनं। व्यास उवाच स्वारोचिषे अन्तरे पूर्वं सुरतः नाम पार्थिवः बभूव परम उदारः प्रजापालनतत्परः सत्यवादी कर्मपरः ब्राह्मणानां च पूजकः गुरुभक्तिरतः नित्यं स्वधारगमने रतः दानशीलः अविरोधी च धनुर्वेद एकपारगः एवं पालयतो राज्यं म्लेच्छाः पर्वतवासिनः बलात् शत्रुत्वम् आपन्नाः सैन्यं कृत्वा चतुर्विधं हस्ते अश्वरथपादाति सहिताः ते मदोत्कटाः कोलाविध्वंसिनः प्राप्ताः पृथ्वीग्रहणतत्पराः सुरतः सैन्यम् आदाय सम्मुखः अपद्यत युद्धं समभवत् घोरं तस्य तैः अतिदारुणैः म्लेच्छानां तु बलं स्वल्पं राज्ञः तद्बलम् अद्भुतं तथापि तैः जितः युद्धे दैवात् राजा पराजितः भग्नश्च स्वपुरं प्राप्तः सुरक्षं धर्म दुर्गमण्डितं चिन्तयामास मेधावी राजा नीतिविचक्षणः प्रधानान् विमना दृष्ट्वा शत्रुपक्ष समाश्रितान् स्थानं गृहीत्वा विपुलं परिका दुर्गमण्डितं कालप्रतीक्षा कर्तव्या किं वा युद्धं वरं मतं मन्त्रिणः शत्रुवशगाः मन्त्रयोग्याः न ते किल किं करोमि इति मनसा भूपतिः सम् अचिन्तयत् कदाचित् ते गृहीत्वा मां पापाचाराः परा आश्रिताः शत्रुभ्यः अथ प्रदास्यन्ति तदा किं वा भविष्यति पापबुद्धिषु विश्वासः न कर्तव्यः कदाचन किन्न ते वै प्रकुर्वन्ति ये लोभवशगाः नराः भ्रातरं पितरं मित्रं सुहृदं बान्धवं तथा गुरुं पूज्यं द्विजं द्वेष्टि लोभाविष्टः सदा नरः तस्मात् मया न कर्तव्यः विश्वासः सर्वथा अधुना मन्त्रिवर्गे अतिपापिष्टे शत्रुपक्ष समाश्रिते इति संचिन्त्य मनसा राजा परमदुर्मनाः एकाकी हयमारुह्य निर्जगाम पुरात्ततः असहायः अथ निर्गत्य गहनं वनमाश्रितः चिन्तयामास मेधावी क्व गन्तव्यं मया पुनः योजनत्रयं मात्रे तु मुनेः आश्रमम् उत्तमं ज्ञात्वा जगाम भूपालः तापसस्य सुमेधसः बहुवृक्ष समायुक्तं नदीपुलिनसंश्रितं निर्वैर श्वापदाकीर्णं कोकिल अरावमण्डितं शिष्य अध्ययन शब्द आढ्यं मृगयूत शत आवृतं नीवार अन्न सुपक्व आढ्यं सुपुष्पफलपादपं होम धूम सुगन्धेन प्रीतिदं प्राणिनां सदा वेदध्वनि सम आक्रान्तं स्वर्गादपि मनोहरं दृष्ट्वा तम् आश्रमं राजा बभूव असौ मुदान्वितः भयं त्यक्त्वा मतिं चक्रे विश्रामाय द्विजाश्रमे आसज्य पादपे अश्वं तु जगाम विनयान्वितः दृष्ट्वा तं मुनिम् आसीनं सालच्छायासु संश्रितं मृग अजिन आसनं शान्तं तपसा अतिकृशं रुजम् अध्यापयन्तं शिष्यांश्च वेदशास्त्रार्थदर्शिनं रहितं क्रोधलोभाद्यैः द्वन्द्व अतीतं विमत्सरम् आत्मज्ञानरतं सत्यवादिनं शमसंयुतं तं वीक्ष्य भूपतिः भूमौ पपात दण्डवत् तदा तद् अग्रे अश्रुजलापूर्णनयनः प्रेमसंयुतः उत्तिष्ठ उत्तिष्ठ भद्रं ते तम् उवाच तदा मुनिः शिष्यः ददौ भृजीं तस्मै गुरुणा नोदिताः तदा उत्थाय नृपतिः तस्यां सम् आसीनः तद् आज्ञया अर्घ्यपाद्य अर्हणं चक्रे सुमेधा विधिपूर्वकं पप्रच्छ अत्र कुतः प्राप्तः कस्त्वं चिन्तापरः कथं कथयस्व यथा कामं संवृतं कारणं तु इह किम् आगमनकृत्यं मे ते ब्रूहि कार्यं मनोगतं करिष्ये वाञ्छितं कामम् असाध्यमपि यत्तव
राजोवाच सुरथो नाम राजा अहं शत्रुभिश्च पराजितः त्यक्त्वा राज्यं गृहं भार्याम् अहं ते शरणं गतः यद् आज्ञापयसे ब्रह्मन् तद् अहं भक्तितत्परः करिष्यामि न मे त्राता त्वद् अन्यः पृथ्वीतले शत्रुभ्यो मे भयं घोरं प्राप्तः अस्मि अद्य तव अन्तिकं त्रायस्व मुनिशार्दूल शरणागतवत्सल ऋषिर्वाच निर्भयं वस राजेन्द्र न अत्र ते शत्रवः किल आगमिष्यन्ति बलिनः निश्चयं तपसः बलात् न अत्र हिंसा प्रकर्तव्या वनवृत्त्यात् नृपोत्तम कर्तव्यं जीवनं शस्त्रैः निवार फलमूलकैः व्यास उवाच इति तस्य वचः श्रुत्वा निर्भयः स नृपः तदा उवास आश्रमे एव असौ फलमूल अशनः शुचिः कदाचित् सः नृपः तत्र वृक्षच्छायां समाश्रितः चिन्तयामास चिन्तार्थः गृह एव गत आशयः राज्यं मे शत्रुभिः प्राप्तं म्लेच्छैः पापरतैः सदा सम्पीडिताः स्युः लोकाः तैः दुराचारैः गतत्रपैः गजाश्च तुरगाः सर्वे दुर्बलाः भक्ष्यवर्जिताः जाताः स्युः न अत्र सन्देहः शत्रुणा परिपीडिताः सेवका मम सर्वे ते शत्रूणां वशवर्तिनः दुःखिता एव जाताः स्युः पालिता ये मया पुरा धनं मे सुदुराचारैः असद्व्ययपरैः परैः द्यूतासव भुजिष्यादि स्थाने स्यात् प्रापितं किल कोशक्षयं करिष्यन्ति व्यसनैः पापबुद्धयः न पात्रदाननिपुणाः म्लेच्छाः ते मन्त्रिणो अपि मे इति चिन्तापरः राजा वृक्षमूलस्थितः यदा तदा आजगाम वैश्यस्तो कश्चिद् आर्तिपरः तथा नृपेण पुरतः दृष्टः पार्श्वे तत्र उपवेशितः पप्रच तं नृपः को असि कुत एव आगतः वनं को असि कस्माच्च दीनो असि हरिणः शोकपीडितः ब्रूहि सत्यं महाभाग मैत्री सप्तपदी तथा मथा व्यास उवाच तच्छ्रुत्वा वचनं राज्ञः तम् उवाच विशोत्तमः उपविश्य स्थिरः भूत्वा मत्वा साधु समागमं वैश्य उवाच मित्र अहं वैश्यजातीयः समाधिर्नाम विश्रुतः धनवान् धर्मनिपुणः सत्यवाग् अनसूयकः पुत्रदारैः निरस्तः अहं धनलुब्धैः असाधुभिः कृपण इति मिषं कृत्वा त्यक्त्वा मायां सुदुस्त्यजाम् स्वजनेन स संत्यक्तः प्राप्तो अस्मि वनम् आशुभै को असि त्वं भाग्यवान् वासि कथय स्वप्रिय अधुना राजोवाच सुरतो नाम राजाहं दस्युभिः पीडितः अभवं प्राप्तो अस्मि गतराज्यः अत्र मन्त्रिभिः परिवञ्चितः दिष्ट्या त्वम् अत्र मित्रं मे मिलितः असि विशोत्तम सुखेन विहरिष्यावः वने अत्र शुभपादपे शोकं त्यज महाबुद्धे स्वस्थः भव विशोत्तम अत्रैव च यथा कामं सुखं तिष्ठ मया सह वैश्य उवाच कुटुम्बं मे निरालम्बं मया हीनं सुदुःखितं भविष्यति च चिन्तार्थं व्याधिशोक उपतापितं भार्यादेहे सुखं न वा पुत्रदेहे न वा सुखम् इति चिन्तातुरं चेतः न मे शाम्यति भूमिप कदा द्रक्ष्ये सुतं भार्यां गृहं स्वजनमेव च स्वस्थं न मन्मनः राजन् गृहचिन्ताकुलं वृषं राजोवाच यैः निरस्तो असि पुत्रादेः असद्वृत्तैः सुबालिशैः तान् दृष्ट्वा किं सुखं ते अद्य भविष्यति महामते हितकारी वरः शत्रुः दुःखदाः सुहृदः कुतः तस्मात् स्थिरं मनः कृत्वा विहरस्व मया सह वैश्य उवाच मनो मे न स्थिरं राजन् भवति अद्य सुदुःखितं चिन्तया अत्र कुटुम्बस्य दुस्त्यजस्य दुरात्मभिः राजोवाच ममापि राज्यजं दुःखं दुनोति किल मानसं पृच्छावः अद्य मुनिं शान्तं शोकनाशनम् औषधं व्यास उवाच इति कृत्वा मतिं तौ तु राजा वैश्यश्च जग्मतुः मुनिं तौ विनय उपेतौ प्रष्टुं शोकस्य कारणं गत्वा तं प्रणिपत्य आह राजा ऋषिम् अनुत्तमम् आसीनं सम्यक् आसीनः शान्तं शान्तिम् उपागतः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां पंचमस्कन्धे सुरतराजसमाधि वैश्यः वैश्योः मुनिसमीपे गमनं नाम 32 सर्वं जगदम्बार्पणमस्तु। अथ 33 राजोवाच
मुने वैश्यो अयमधुना वने मे मित्रतां गतः पुत्रदारे हि निरस्तो अयं प्राप्तः अत्र मम सङ्गमं कुटुम्बविरहेण असौ दुःखितः अतीव दुर्मनाः न शान्तिम् उपयाति एष तथापि मम साम्प्रतं गतराज्यस्य दुःखेन शोकार्ता अस्मि महामते निष्कारणं च मे चिन्ता हृदयात् न निवर्तते हया मे दुर्बलाः स्युः किं गजाः शत्रुवशं गताः भृत्यवर्गः तथा दुःखी जातः स्यात्तु मया विना कोशक्षयं करिष्यन्ति रिपवः अतिबलात् क्षणात् इत्येवं चिन्तयानस्य न मे निद्रा तनौ सुखं जानामि इदं जगन्मिथ्या स्वप्नवत् सर्वमेव हि जानतो अपि मनोभ्रान्तं न स्थिरं भवति प्रभो को अहं के अश्वाः गजाः के अमी न ते मे च सहोदराः न पुत्रा न च मित्राणि येषां दुःखं दुनोति मां भ्रमो अयम् इति जानामि तथापि मम मानसः मोहो नैव अपसरति किं तत्कारणम् अद्भुतं स्वामिन् त्वमसि सर्वज्ञः सर्वसंशयनाशकृत् कारणं ब्रूहि मोहस्य मम अस्य च दयानिधे व्यास उवाच इति पृष्ठः तदा राज्ञा सुमेधा मुनिसत्तमः तमुवाच परं ज्ञानं शोकमोहविनाशनं ऋषिरुवाच शृणु राजन् प्रवक्ष्यामि कारणं बन्धमोक्षयोः महामाया इति विख्याता सर्वेषां प्राणिनाम् इह ब्रह्मा विष्णु तथा ईशानः तुराशाट् वर्णः अनिलः सर्वे देवाः मुनयाश्च गन्धर्व उरगराक्षसाः वृक्षाश्च विविधवल्लयः पशवः मृगपक्षिणः मायादीनाश्च ते सर्वे भाजनं बन्धमोक्षयोः तया सृष्टम् इदं सर्वं जगत्स्थावरजङ्गमं तद्वशे वर्तते नूनं मोहजालेन यन्त्रितं त्वं कियान् मानुषेषु एकः क्षत्रियः रजसा विलः ज्ञानिनामपि चेतांसि मोहयति अनिशं हि सा ब्रह्मेश वासुदेवाद्याः ज्ञाने सति अपि शेषतः ते अपि रागवशात् लोके भ्रमन्ति परिमोहिताः पुरा सत्ययुगे राजन् विष्णुर्नारायणः स्वयं श्वेतद्वीपं समासाद्य चकार विपुलं तपः वर्षाणाम् अयुतं यावत् ब्रह्मविद्या प्रसक्तये अनश्वर सुखाय असौ चिन्तयानः ततः परम् एकस्मिन् निर्जने देशे ब्रह्मापि परम अद्भुते स्थितः तपसि राजेन्द्र मोहस्य विनिवृत्तये कदाचित् वासुदेवः असौ स्थलान्तरमतिः हरिः तस्मादेशात् समुत्थाय जगाम अन्यद्दिदृक्षया चतुर्मुखोऽपि राजेन्द्र तथैव निःसृतः स्थलात् मिलितौ मार्गमध्ये तु चतुर्मुख चतुर्भुजौ अन्योन्यं पृष्टवन्तौ तौ कस्त्वम् इति स्म ब्रह्मा प्रोवाच तं देवं कर्ता अहं जगतः किल विष्णुः तमाह भो मूर्ख जगत्कर्ता अहम् अच्युतः त्वं कियान् बलहीनो असि रजोगुणसमाश्रितः सत्त्वाश्रितं हि मां विद्धि वासुदेवं सनातनं मया त्वं रक्षितः अद्य एव कृत्वा युद्धं सुदारुणं शरणं मे सम् आयातः दानवाभ्यां प्रपीडितः मया तौ निहतौ कामं दानवो मधुकैडभौ कथं गर्वयसे मन्द मोहो अयं त्यज साम्प्रतं न मत्तः अपि अधिकः कश्चित् संसारे अस्मिन् प्रसारिते ऋषिरुवाच एवं प्रवदमानौ तौ ब्रह्मा विष्णु परस्परं स्फुरद् ओष्ठौ वेपमानौ लोहिताक्षौ बभूवतुः प्रादुर्बभूव सहसा तयोः विवदमानयोः मध्ये लिङ्गं सुधाश्वेतं विपुलं दीर्घम् अद्भुतम् आकाशे तरसा तत्र वाग् उवाच अशरीरिणि तौ सम्बोध्य महाभागौ विवदन्तौ परस्परं ब्रह्मन् विष्णो विवादं मा कुरुतां वां परस्परं लिङ्गस्य अस्य परं पारम् अधस्तात् उपरि ध्रुवं यो याति युवयोः मध्ये स श्रेष्ठः वां सदैव हि एकः प्रयातु पातालम् आकाशम् अपरः अधुना प्रमाणं मे वचः कार्यं त्यक्त्वा वादं निरर्थकं मध्यस्थः सर्वदा कार्यः विवादे अस्मिन् द्वयोः इह ऋषिरुवाच तच्छ्रुत्वा वचनं दिव्यं सज्जीभूतौ कृत उद्यमौ जग्मतुः मातुम् अग्रस्थं लिङ्गम् अद्भुतदर्शनं पातालम् अगमत् विष्णुः ब्रह्मा अपि आकाशमेव च परिमातुं महालिङ्गं स्वमहत्वविवृद्धये विष्णुः गत्वा कियद्देशं श्रान्तः सर्वात्मना यतः न प्राप अन्तं स लिङ्गस्य परिवृत्य ययौ स्थलं ब्रह्मा अगच्छत् ततश्च ऊर्ध्वं पतितं केतकीदलं शिवस्य मस्तकात् प्राप्य परावृत्तः मुदावृतः आगत्य तरसा ब्रह्मा विष्णवे केतकीदलं दर्शयित्वा च विततम् उवाच
मदमोहितः लिङ्गस्य मस्तकात् एतद् गृहीतं केतकीदलम् अभिज्ञानाय च आनीतं तव चित्तप्रशान्तये। श्रुत्वा तद् ब्रह्मणः वाक्यं दृष्ट्वा च केतकीदलं हरिः तं प्रत्युवाच इदं साक्षिकः कथय अधुना। यथार्थवादी मेधावी सदाचारः शुचिः समः साक्षी भवति सर्वत्र विवादे सम उपस्थिते। ब्रह्मोवाच दूरदेशात् सम आयाति साक्षिकः समये अधुना यत् सत्यं तद्वचः सा इयं केतकी कथयिष्यति इत्युक्त्वा प्रेरिता तत्र ब्रह्मणा केतकी स्फुटं वचनं प्राह तरसा शार्ङ्गिनं प्रत्यबोधयत्। शिवमूर्ध्नि स्थितां ब्रह्मा गृहीत्वा मां सम आगतः सन्देहो अत्र न कर्तव्यः त्वया विष्णो कदाचन। मम वाक्यं प्रमाणं हि ब्रह्मा पारङ्गतः अस्यः गृहीत्वा मां सम आयातः शिवभक्तैः समर्पितां केतक्या वचनं श्रुत्वा हरिः आह स्मयन्निव महादेवः प्रमाणं मे यदि असौ वचनं वदेत्। ऋषिरुवाच तदाकर्ण्य हरेः वाक्यं महादेवः सनातनः कुपितः केतकीं प्राह मिथ्यावादिनी मा वद गच्छतः मध्यतः प्राप्ता पतिता मस्तकात् मम मिथ्या अभिभाषिणी त्यक्ता मया त्वं सर्वदा एव हि। ब्रह्मा लज्जापरः भूत्वा ननाम मधुसूदनं शिवेन केतकी त्यक्ता तद्दिनात् कुसुमेषु वै। एवं मायाबलं विद्धि ज्ञानिनामपि मोहदम् अन्येषां प्राणिनां राजन् का वार्ता विभ्रमं प्रति। देवानां कार्यसिद्ध्यर्थं सर्वदा एव रमापतिः दैत्यान् वञ्चयते च आशु त्यक्त्वा पापभयं हरिः। अवतारकरः देवः नानायोनिषु माधवः त्यक्त्वा आनन्दसुखं दैत्यैः युद्धं चैव अकरोत् विभुः। नूनं मायाबलं च एतत् माधवे अपि जगद्गुरौ सर्वज्ञे देवकार्यांशे का वार्ता अन्यस्य भूपते। ज्ञानिनामपि चेतांसि परमा प्रकृतिः किल बलात् आकृष्य मोहाय प्रयच्छति महीपते। मया प्राप्तम् इदं सर्वं भगवत्या चराचरं मोहदा ज्ञानदा सा एव बन्धमोक्षप्रदा सदा। राजोवाच भगवन् ब्रूहि मे तस्याः स्वरूपं बलम् उत्तमम् उत्पत्तिकारणं वापि स्थानं परमकं च यत्। ऋषिरुवाच न च उत्पत्तिः न आदित्वात् नृप तस्याः कदाचन नित्या एव सा परा देवी कारणानां च कारणं वर्तते सर्वभूतेषु शक्तिः सर्वात्मना नृप। शश्वत् शक्तिहीनः तु प्राणी भवति सर्वथा चित्शक्तिः सर्वभूतेषु रूपं तस्याः तदेव हि। आविर्भावतिरोभावौ देवानां कार्यसिद्धये यदा स्तुवन्ति तां देवाः मनुजाश्च विशाम्पते। प्रादुर्भवति भूतानां दुःखनाशाय च अम्बिका नानारूपधरा देवी नानाशक्तिसमन्विता। आविर्भवति कार्यार्थं स्वेच्छया परमेश्वरी दैवादीना न सा देवी यदा सर्वे सुरा नृप। न कालवशः नित्यं पुरुषार्थप्रवर्तिनी अकर्ता पुरुषः द्रष्टा दृश्यं सर्वमिदं जगत्। दृश्यस्य जननी सा एव देवी सतसत् आत्मिका पुरुषं रञ्जयति एका कृत्वा ब्रह्माण्ड नाटकं। रञ्जिते पुरुषे सर्वं संहरति अतिरंहसा तया निमित्तभूताः ते ब्रह्म विष्णु महेश्वराः कल्पिताः स्वस्वकार्येषु प्रेरिताः लीलया तु अमी स्व अंशं तेषु समारोप्य कृताः ते बलवत्तराः दत्ताश्च शक्तयः तेभ्यः गीः लक्ष्मीः गिरिजा तदा ते तां ध्यायन्ति देवेशाः पूजयन्ति परां मुदा ज्ञात्वा सर्वेश्वरीं शक्तिं सृष्टिस्थितिविनाशिनी। एतत्ते सर्वमाख्यातं देवी माहात्म्यमुत्तमं मम बुद्धि अनुसारेण न अन्तं जानामि भूपते। इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे देवी माहात्म्यवर्णनं नाम त्रयस्त्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुस्त्रिंशोऽध्यायः। राजोवाच भगवन् ब्रूहि मे सम्यक् तस्याः आराधने विधिं पूजाविधिं च मन्त्रां च तथा होमविधिं वद। ऋषिरुवाच शृणु राजन् प्रवक्ष्यामि तस्याः पूजाविधिं शुभं कामदं मोक्षदं नृणां ज्ञानदं दुःखनाशनम्। आदौ स्नानविधिं कृत्वा शुचिः शुक्ल अम्बरः नरः आचम्य प्रयतः कृत्वा शुभम् आयतनं निजं ततो अवलिप्तभूम्यां तु संस्थाप्य आसनम् उत्तमं तत्र उपविश्य विधिवत् त्रिः आचम्य मुदान्वितः पूजाद्रव्यं सुसंस्थाप्य यथाशक्ति अनुसारतः प्राणायामं ततः कृत्वा भूतशुद्धिं विधाय च कुर्यात्। प्राणप्रतिष्ठां तु संवारं प्रोक्ष्य मन्त्रतः कालज्ञानं ततः कृत्वा न्यासं कुर्यात् यथाविधि। शुभे ताम्रमये पात्रे चन्दनेन सितेन च षट्कोणं विलिखेत् यन्त्रं
च अष्टकोणं ततो बहिः नवाक्षरस्य मन्त्रस्य बीजानि विलिखेत् ततः कृत्वा यन्त्रप्रतिष्ठां च वेदोक्तं संविधाय च अर्चां वा दातवीं कुर्यात् पूजामन्त्रैः शिवोदितैः पूजनं पृथ्वीपाल भगवत्याः प्रयत्नतः कृत्वा वा विधिवत् पूजाम् आगमोक्तां समाहितः जपेत् नवाक्षरं मन्त्रं सततं ध्यानपूर्वकं होमं दश अंशतः कुर्यात् दशांशेन च तर्पणं भोजनं ब्राह्मणानां च तद् अंशांशेन कारयेत् चरित्रत्रयपाठं च नित्यं कुर्यात् विसर्जयेत् नवरात्रवतं चैव विधेयं विधिपूर्वकम् अश्विने च तथा चैत्रे शुक्ले पक्षे नराधिप नवरात्र उपवासः वै कर्तव्यः शुभम् इच्छता होम सुविपुलः कार्यः जप्यमन्त्रैः सुपायसैः शर्करा घृतं मिश्रैः च मधुयुक्तैः सुसंस्कृतैः छागमांसेन वा कार्यः बिल्वपत्रैः तथा शुभैः हयारिकुसुमैः रक्तैः तिलैः वा शर्करायुतैः अष्टम्यां च चतुर्दश्यां नवम्यां च विशेषतः कर्तव्यं पूजनं देव्याः ब्राह्मणानां च भोजनं निर्धनः धनम् आप्नोति रोगी रोगात् प्रमुच्यते अपुत्रः लभते पुत्रान् शुभांश वशवर्तिनः राज्यभ्रष्टः नृपः राज्यं प्राप्नोति सार्वभौमिकं शत्रुभिः पीडितः हन्ति रिपुं मायाप्रसादतः विद्यार्थी पूजनं यः तु करोति नियत इन्द्रियः अनवद्यां शुभां विद्यां विन्दते न अत्र संशयः ब्राह्मणः क्षत्रियः वैश्यः शूद्रः वा भक्तिसंयुतः पूजये जगतां दात्री स सर्वसुखभाक् भवेत् नवरात्रव्रतं कुर्यात् नर नारी गणश्च यः वाञ्छितं फलम् आप्नोति सर्वदा भक्तितत्परः आश्विने शुक्लपक्षे तु नवरात्रव्रतं शुभं करोति भावसंयुक्तः सर्वान् कामान् अवाप्नुयात् विधिवत् मण्डलं कृत्वा पूजास्थानं प्रकल्पयेत् कलशं स्थापयेत् तत्र वेदमन्त्रविधानतः यन्त्रं सुरुचिरं कृत्वा स्थापयेत् कलशोपरि वापयित्वा यवांश्चारून् पार्श्वतः परिवर्तितान् कृत्वा उपरि वितानं च पुष्पमाला समावृतं धूपदीपसंयुक्तं कर्तव्यं चण्डिकागृहं त्रिकालं तत्र कर्तव्या पूजा शक्ति अनुसारतः वित्तशाठ्यं न कर्तव्यं चण्डिकायाश्च पूजने धूपैः दीपैः सुनैवेद्यैः फलपुष्पैः अनेकशः गीतवाद्यैः स्तोत्रपाठैः वेदपारायणैः तथा उत्सवः तत्र कर्तव्यः नानावादित्रसंयुतैः कन्याकानां पूजनं च विधेयं विधिपूर्वकं चन्दनैः भूषणैः वस्त्रैः भक्ष्यैश्च विविधैः तथा सुगन्ध तैलमाल्यैश्च मनसः रुचिकारकैः एवं सम्पूजनं कृत्वा होमं मन्त्रविधानतः अष्टम्यां वा नवम्यां वा कारयेत् विधिपूर्वकं ब्राह्मणान् भोजयेत् पश्चात् पारणं दशमी दिने कर्तव्यं शक्तितः दानं देयं भक्तिपरैः नृपैः एवं यः कुरुते भक्त्या नवरात्रव्रतं नरः नारी वा सदवा भक्त्या विधवा वा पतिव्रता इह लोके सुखं भोगान् प्राप्नोति मनसा ईप्सितान् देहान्ते परमं स्थानं प्राप्नोति व्रततत्परः जन्मान्तरे अम्बिका भक्तिः भवति अव्यभिचारिणी जन्म उत्तमकुले प्राप्य सदाचारः भवेत् हि सः नवरात्रव्रतं प्रोक्तं व्रतानाम् उत्तमं व्रतम् आराधनं शिवायाः तु सर्वसौख्यकरं परम् अनेन विधिना राजन् सम् आराधय चण्डिकां जित्वा रिपून् अस्खलितं राज्यं प्राप्स्यसि अनुत्तमं सुखं च परमं भूप देहे अस्मिन् स्वगृहे पुनः पुत्रदारान् सम् आसाद्य लप्स्यसे न अत्र संशयः वैश्योत्तम त्वमेव अद्य सम् आराधय कामदां देवीं विश्वेश्वरी मायां सृष्टिसंहारकारिणीं स्वजनानां च मान्यः त्वं भविष्यसि गृहे गतः सुखं सांसारिकं प्राप्य यथा अभिलषितं पुनः देवी लोके शुभे वासः भविता तेन संशयः न आराधिता भगवती यैः ते नरकभागिनः इह लोके अतिदुःखार्ताः नानारोगैः प्रपीडिताः भवन्ति मानवाः राजन् शत्रुभिश्च पराजिताः निष्कलत्रा हि अपुत्राश्च तृष्णार्ताः
स्तब्धबुद्धयः बिल्वीदलैः करवीरैः शतपत्रैश्च चम्पकैः अर्चिता जगतां धात्री यैः ते अतीव विलासिनः भवन्ति कृतपुण्यास्ते शक्तिभक्तिपरायणाः धनविभवसु काड्या मानवाः मानवन्तः सकलगुणगणानां भाजनं भारतीशाः निगमपठितमन्त्रैः पूजिता यैः भवानी नृपतितिलकमुख्याः ते भवन्ति इह लोके इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रसंहितायां पञ्चमस्कन्धे भगवत्याः पूजा आराधनविधिवर्णनं नाम चतुस्त्रिंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पञ्चत्रिंशोऽध्यायः। व्यासोवाच इति तस्य वचः श्रुत्वा दुःखितौ वैश्यपार्थिवौ प्रणिपत्य मुनिं प्रीत्या प्रश्रया अवनतौ वृषं हर्षेण उत्फुल्लनयनौ ऊचतुः वाक्यकोविदौ कृताञ्जलिपुटौ शान्तौ भक्तिप्रवणचेतसौ भगवन् भावितौ अद्य शान्तौ दीनौ शुचान्वितौ तव सूक्त सरस्वत्या गङ्गया इव भगीरथः साधवः सम्भवन्ति इह परोपकृति तत्पराः अकृत्रिमगुण आरामाः सुखदाः सर्वदेहिनां पूर्वपुण्यप्रसङ्गेन प्राप्तः अयम् आश्रमः शुभः तव आवाभ्य महाभाग महादुःखविनाशकः भवन्ति मानवा भूमौ बहवः स्वार्थतत्पराः परार्थसाधने दक्षाः केचित् क्वा अपि भवादृशाः दुःखितो अहं मुनिश्रेष्ठ वैश्यो अयं च अतिदुःखितः उभौ संसारसन्तप्तौ तव आश्रमपदे मुदा दर्शनात्येव ह्ये देव विद्वन् गतं दुःखम् इह आवयोः देहजं मानसं वाक्यश्रवणादेव साम्प्रतं धन्यौ आवां कृतकृत्यौ जातौ सूक्ति सुधा रसात् भावितौ भवता ब्रह्मन् कृपया करुणार्णव गृहाण अस्मत्करौ साधो नय पारं भवार्णवे मग्नौ शान्तौ इति ज्ञात्वा मन्त्रदानेन साम्प्रतं तपः कृत्वा अतिविपुलं सम् आराध्य सुखप्रदां सम्प्राप्य दर्शनं भूयः यास्यावः निजमन्दिरं वदनात् तव सम्प्राप्य देवी मन्त्रं नवाक्षरं स्मरणं च करिष्यावः निराहारौ धृतव्रतौ व्यासोवाच इति संजोदितः ताभ्यां सुमेधा मुनिसत्तमः ददौ मन्त्रं शुभं ताभ्यां ध्यानबीजपुरस्सरं तौ च प्राप्य पुनः मन्त्रं सम्मन्त्रय गुरुदेवतौ जग्मतुः वैश्यराजानौ नदीतीरम् अनुत्तमम् एकान्ते विजने स्थाने कृत्वा आसनपरिग्रहम् उपविष्टौ स्थिरप्रज्ञौ तौ अतीव कृशोदरौ मन्त्रजाप्य रथौ शान्तौ चरित्रत्रयपाठकौ निन्यतुः मासम् एकं तु तत्र ध्यानपरायणौ तयोः मासव्रतेन एव जाता प्रीतिः अनुत्तमा पादाम्बुजे भवान्याः तु स्थिरा बुद्धिः तथापि अलं कदाचित् पादयोः गत्वा मुनेः तस्य महात्मनः कृतप्रणाम अवगत्य तस्तुश्च कुश आसने न अन्यकार्यपरौ क्वापि बभूवतुः कदाचन देवी ध्यानपरौ नित्यं जपमन्त्ररतौ सदा एवं जाते तदा पूर्णे तत्र संवत्सरे नृप बभूवतुः फल आहारं त्यक्त्वा पर्ण अशनौ नृप वर्षम् एकं तपस्तत्र चक्रतुः वैश्यपार्थिवौ शुष्कपर्ण अशनौ दान्तौ जपध्यानपरायणौ पूर्णे वर्षद्वये जाते कदाचित् दर्शनं च तौ प्रापतुः स्वप्नमध्ये तु भगवत्याः मनोहरं रक्ताम्बरधरां देवीं चारुभूषणभूषितां कदाचित् नृपतिः स्वप्ने अपि अपश्यत् जगदम्बिकां वीक्ष्य स्वप्ने च तौ देवी प्रीतियुक्तौ बभूवतुः जल आहारैः तृतीये तु स्थितौ संवत्सरे तौ एवं वर्षत्रयं कृत्वा ततः तौ वैश्यपार्थिवौ चक्रतुः तौ तदा चिन्तां चित्ते दर्शनलालसौ प्रत्यक्षं दर्शनं देव्याः न प्राप्तं शान्तिदं नृणां देहत्यागं करिष्यावः दुःखितौ वृषमातुरौ इति संचिन्त्य मनसा राजा कुण्डं चकारः त्रिकोणं सुस्थिरं सौम्यं हस्तमात्र प्रणामतः संस्थाप्य पावकं राजा तथा वैश्यः अतिभक्तिमान् जुहाव असौ निजं मासं चित्वा पुनः मांसं चित्वा पुनः तथा वैश्यः अपि दीप्ते अग्नौ स्वमांसं प्राक्षिपत् तदा
रुधिरेण बलिं च अस्यै ददतुः तौ कृत उद्यमौ तथा भगवती दत्त्वा प्रत्यक्षं दर्शनं तयोः प्राह प्रीतिभर उद्भ्रान्तौ दृष्ट्वा तौ दुःखितौ वृषं देवी उवाच वरं वरयभो राजन् यत्ते मनसि वाञ्छितं तुष्टा अहं तपसा ते अद्य भक्तोऽसि त्वं मतो मम वैश्यं प्राह तदा देवी प्रसन्ना अहं महामते किं ते अभीष्टं ददामि अद्य प्रार्थय आशु मनोगतं व्यास उवाच तच्छ्रुत्वा वचनं राजा ताम् उवाच मुदान्वितः देहि मे अद्य निजं राज्यं हतः शत्रुबलं बलात् तम् उवाच तदा देवी गच्छ राजन् निजं गृहं शत्रवः क्षीणसत्त्वाः ते गमिष्यन्ति पराजिताः मन्त्रिणः ते समागम्य ते प्रतिष्यन्ति पादयोः कुरु राज्यं महाभाग नगरे स्वं यथा सुखं कृत्वा राज्यं सुविपुलं वर्षाणामयुतं नृप देहान्ते जन्म सम्प्राप्य सूर्याच्च भवितामनुः व्यास उवाच वैष्ण्यः ताम् अपि उवाच इदं कृताञ्जलिपुटः शुचिः न मे गृहेण कार्यं वै न पुत्रेण धनेन वा सर्वं बन्धकरं मातः स्वप्नवत् नश्वरं स्फुटं ज्ञानं मे देहि विशदं मोक्षदं बन्धनाशनम् असारे अस्मिंश्च संसारे मूढा मज्जन्ति पामराः पण्डिताः सन्तरन्ति इह तस्मात् न इच्छन्ति संसृतिं व्यास उवाच तदा आकर्ण्य महामाया वैश्यं प्राह पुरस्थितम् वैश्यवर्य तव ज्ञानं भविष्यति न संशयः इति दत्त्वा वरं ताभ्यां तत्र एव अन्तर्दीयत अदर्शनं गतायां तु राजा तं मुनिसत्तमं प्रणम्य हयमारुह्य गमनाय मनोददे तदा एव तस्य सचिवाः तत्र आगत्य नृपं प्रजाः प्रणेमुः विनया उपेताः तम् ऊचुः प्राञ्जलिः स्थिताः राजन्स्ते शत्रवः सर्वे पापाच्च निहतारणे राज्यं निष्कण्टकं भूप कुरुष्व पुरम् आस्थितः तच्छ्रुत्वा वचनं राजा नत्वा तं मुनिसत्तममापृच्छ्य निर्ययौ तत्र मन्त्रिभिः परिवारितः सम्प्राप्य च निजं राज्यं दारान् स्वजन बान्धवान् बुभुजे पृथिवीं सर्वां तथा सागरमेकलां वैश्योऽपि ज्ञानमासाद्य मुक्तसङ्गः समन्ततः काल अतिवाहनं तत्र मुक्तबन्धश्चकारः तीर्थेषु विचरन् गायन् भगवत्याः गुणानथ एतत्ते कथितं देव्याः चरितं परम अद्भुतम् आराधनफलप्राप्तिः यथावत् भूप वैश्ययोः दैत्यानां हननं प्रोक्तं प्रादुर्भावः तथा शुभः एवं प्रभावा सा देवी भक्तानाम् अभयप्रदा यशृणोति नरो नित्यम् एतदाख्यानम् उत्तमं सम्प्राप्नोति नरः सत्यं संसार सुखम् अद्भुतं ज्ञानदं मोक्षदं चैव कीर्तिदं सुखदं तदा भावनं श्रवणात् नूनम् एतदाख्यानम् अद्भुतम् अखिलार्थप्रदं रूढां सर्वधर्मसमावृतं धर्मार्थकाममोक्षाणां कारणं परमं मतं सूत उवाच जनमेजयेन राज्ञा असौ पृष्टः सत्यवती सुतः उवाच संहितां दिव्यां व्यासः सर्वार्थतत्त्ववित् चरितं चण्डिकायाः तु शुम्भदैत्यवधाश्रितं कथयामास भगवान् कृष्णः कारुणिकः मुनिः इति वः कथितः सारः पुराणानां मुनीश्वराः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रसंहितायां पञ्चमस्कन्धे सुरथराजसमाधि वैश्ययोः देवी भक्त्या इष्टप्राप्तिवर्णनं नाम पञ्चत्रिंशोऽध्यायः पञ्चमस्कन्धः समाप्तः सर्वं जगदम्बार्पणमस्तु।